अथ श्री कनकधारा स्तोत्रम्। अंगं हरिः पुलकभूषणमाश्रयन्ते भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया। मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपा प्रणहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायः। विश्वामरेन्द्रपदविभ्रमदानदक्ष मानन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषेदतु मये क्षणमेक्षणार्ध मिन्दीवरोदरसहोदरमिन्दिरायः। आमीलिताक्षमधिगम्य मुदा मुकुन्द मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्षनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायः। बाह्यन्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाया। कालाम्बुदालिललितोरसिकैटभारेर्धाराधरे स्फुरत्या तडितङ्गनेव मातुः समस्तजगतां वहनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनायः। प्राप्तं पदं प्रथमतः कलियत्प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्या पतेत्तदिहमन्थरमीक्षणार्धं मन्दालसंचमकरालयकन्यकायः। दद्यादयानुपवनो द्रविडाम्बुधारा मस्मिन्न किञ्चन विहङ्गशिशो विषण्ये दुष्कर्मधर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाः। इष्टाविशिष्टमतयोऽपि यया दयार्द दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते सृष्टिः प्रहिष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टिराया। गिरिदेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिसुसंस्थितायै तस्मै नमस्तु भुवनैकगुरोत्तरुण्यै। श्रुत्यै नमस्तु शुभकर्मफलप्रसूत्यै रत्यै नमस्तु रमणीयगुणार्णवायै। शक्त्यै नमस्तु शतपत्रनिकेतनायै पुष्ट्यै नमस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नालिकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभृत्ते नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि त्वं द्वन्द्वनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये। यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसे स्वां मुरारिहृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवते हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम्। दिग्धस्थिभिः कनककुम्भमुखावसृष्ट
सर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिरमुभिरन्वं त्रये मयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः। अथ श्री अष्टलक्ष्मीस्तोत्रम्। सुमनसवन्दित सुन्दरि माधवी चन्द्र सहोदरि हेममये मुनिगणवन्दित मोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते पंकजवासिनि देवसुपूजित सद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदन कामिनि आदिलक्ष्मि सदा पालय माम् आदिलक्ष्मि सदा पालय माम्। अयि कलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदन कामिनि धान्यलक्ष्मि सदा पालय माम् धान्यलक्ष्मि सदा पालय माम्। जय जय वर्षिणि वैष्णव भार्गव मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजित शीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मि सदा पालय माम् धैर्यलक्ष्मि सदा पालय माम्। जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रद शास्त्रमये रथगजतुरगपदादि समावृत परिजनमण्डित लोकनुते हरिहर ब्रह्म सुपूजित सेवित ताप निवारण पादयुते जय जय हे मधुसूदन कामिनि गजलक्ष्मी परिपालय माम् गजलक्ष्मी परिपालय माम्। अयि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधि लोकहितैषिणि स्वरसप्तभूषित ज्ञानमये सकलसुरासुर देव मुनीश्वर मानव वन्दित पादयुते जय जय हे मधुसूदन कामिनि संतानलक्ष्मि सदा पालय माम् संतानलक्ष्मि सदा पालय माम्। जय कमलासनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदिनमर्चित कुङ्कुमधूसरभूषित वासित वाद्यनुते कनकधरास्तुति वैभव वन्दित शङ्कर देशिक मान्यपदे जय जय हे मधुसूदन कामिनि विजयलक्ष्मि सदा पालय माम् विजयलक्ष्मि सदा पालय माम्। प्रणत सुरेश्वरि भारति भार्गवि लोक विनाशिनि रत्नमये मणिमय भूषित कर्ण विभूषण शांति समावृत हास्य मुखे नवनिधिदायिनि कलिमल हारिणि कामित फलप्रद हस्तयुते जय जय हे मधुसूदन कामिनि विद्यालक्ष्मि सदा पालय माम्
विद्यालक्ष्मी सदा पालय मां। धिमि धिमि धिन् धिमि धिन् धिमि धिन् धिमि दुन्दुभिनादसुपूर्णमये। घुम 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 शङ्खनिनादसुवाद्यनुते। वेदपुराणेतिहास सुपूजित वैदिकमार्ग प्रदर्शयुते। जय जय हे मधुसूदन कामिनि धनलक्ष्मी परिपालय मां। धनलक्ष्मी परिपालय माम्। अथ श्री धनलक्ष्मी स्तोत्रम्। धनदा उवाच देवी देवमुपागम्य नीलकण्ठ मम प्रियं। कृपया पार्वती प्राह शङ्करं करुणाकरं। देव्युवाच ब्रूहि वल्लभसाधूनां दरिद्राणां कुटुम्बिनां। दरिद्रदलनोपाय मञ्जसैव धनप्रदम्। शिव उवाच पूजयन् पार्वती वाक्यमिदमाह महेश्वरः। उचितं जगदम्बासि तव भूतानुकम्पया। ससीतं सानुजं रामं साञ्जनेयं सहानुगं। प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमम्। धनदं श्रद्धानानां सद्यः सुलभकारकं। योगक्षेमकरं सत्यं सत्यमेव वचो मम। पठन्तः पाठयन्तोऽपि ब्रह्मणैरास्तिकोत्तमैः। धनलाभो भवेदासु नाशमेति दरिद्रता। सुभवान् स भवां भूत्यै भक्तिकल्पलतां शुभां। प्रार्थयत्तां यथा कामं कामधेनुस्वरूपिणीं। धन दे देवी दानशीले दयाकरे। त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहम्। धरामरप्रिये पुण्ये धन्ये धनदपूजिते। सुधनं धर्मिके देहि यजमानाय सत्वरं। रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये। शिखि सनमनोत्मूर्ते प्रसीद प्रणते मये। आरक्तचरणाम्भोजे सिद्धि सर्वार्थदायिके। दिव्याम्बरधरे दिव्ये दिव्यमाल्यानुशोभिते। समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते। शरच्चन्द्रमुखे नीले नीलनीरजलोचने। चञ्चरीकचमुचारु श्रीहारकुटिलालके। मत्ते भगवती मातः कलकण्ठरवामृते। हासावलोकनैर्देव्यै भक्तचिन्तापहारिके। रूपलावण्यतारुण्य कारुण्यगुणभाजने। क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्बुजे। रुद्रप्रकाशिते तत्त्वे धर्माधरे धरालये। प्रयच्छ यजमानाय धनं धर्मेकसाधनं। मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके। कृपया करुरागारे पार्थितं कुरु मे शुभे। वसुधे वसुधारूपे वसुवासववन्दिते। धनदे यजमानाय वरदे वरदा भव। ब्रह्मणे ब्राह्मणे पूज्ये पार्वती शिवशङ्करे। स्तोत्रं दरिद्रताव्याधिं शमनं शोधनप्रदं। श्रीकरे शङ्करे श्रीदे प्रसीद मयि किङ्करे। पार्वतीश प्रसादेन सुरेश किङ्करेरितं। श्रद्धया ये पठस्यन्ति पाठयिष्यन्ति भक्तितः। सहस्रमयुतं लक्षं धनलाभो भवेद्ध्रुवं। धनदाय नमस्तुभ्यं निधिपद्माधिपाय च। भवन्तु त्वत्प्रसादान्मे धनधान्यादिसम्पदः।
अङ्गं हरिः पुलकभूषणमाश्रयन्ते भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपा प्रणहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायः विश्वामरेन्द्रपदविभ्रमदानदक्ष मानन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषेदतु मयि क्षणमीक्षणार्ध मिन्दीवरोदरसहोदरमिन्दिरायः आमीलिताक्षमधिगम्य मुदा मुकुन्द मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्षनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायः बाह्यन्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाया कालाम्बुदालिललितोरसिकैटभारेर्धाराधरे स्फुरत्या तडितङ्गनेव मातुः समस्तजगतां वहनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनायः प्राप्तं पदं प्रथमतः कलियत्प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्या पतेत्तदिहमन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकायः दद्यादयानुपवनो द्रविडाम्बुधारा मस्मिन्न किञ्चन विहङ्गशिशो विषण्ये दुष्कर्मधर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द द्रष्ट्या त्रिविष्टपपदं सुलभं लभन्ते सृष्टिः प्रहिष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टिराया गिरिदेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिसुसंस्थितायै तस्मै नमस्तु भुवनैकगुरोत्तरुण्यै श्रुत्यै नमस्तु शुभकर्मफलप्रसूत्यै रत्यै नमस्तु रमणीयगुणार्णवायै शक्त्यै नमस्तु शतपत्रनिकेतनायै पुष्ट्यै नमस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालिकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभृत्ते नमस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि त्वं द्वन्द्वनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसै स्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांसुकगन्धमाल्यशोभे भगवते हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम् दिग्धस्थिभिः कनककुम्भमुखावसृष्ट सर्वाहिनी विमलचारुजलप्लुताङ्गीं
प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिरमुभिरन्ध्वं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः। अथ श्री अष्टलक्ष्मीस्तोत्रम्। सुमनसवन्दित सुन्दरि माधवी चन्द्र सहोदरि हेममये मुनिगणवन्दित मोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते पंकजवासिनि देवसुपूजित सद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदन कामिनि आदिलक्ष्मि सदा पालय माम् आदिलक्ष्मि सदा पालय माम्। अयि कलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदन कामिनि धान्यलक्ष्मि सदा पालय माम् धान्यलक्ष्मि सदा पालय माम्। जय जय वर्षिणि वैष्णव भार्गव मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजित शीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मि सदा पालय माम् धैर्यलक्ष्मि सदा पालय माम्। जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रद शास्त्रमये रथगजतुरगपदादि समावृत परिजनमण्डित लोकनुते हरिहर ब्रह्म सुपूजित सेवित ताप निवारण पादयुते जय जय हे मधुसूदन कामिनि गजलक्ष्मी परिपालय माम् गजलक्ष्मी परिपालय माम्। अयि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधि लोकहितैषिणि स्वरसप्तभूषित ज्ञानमये सकलसुरासुरदेव मुनीश्वर मानववन्दित पादयुते जय जय हे मधुसूदन कामिनि सन्तानलक्ष्मि सदा पालय माम् सन्तानलक्ष्मि सदा पालय माम्। जय कमलासनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदिनमर्चित कुङ्कुमधूसरभूषित वासित वाद्यनुते कनकधरास्तुति वैभववन्दित शङ्कर देशिक मान्यपदे जय जय हे मधुसूदन कामिनि विजयलक्ष्मि सदा पालय माम् विजयलक्ष्मि सदा पालय माम्। प्रणतसुरेश्वरि भारति भार्गवि लोकविनाशिनि रत्नमये मणिमयभूषित कर्णविभूषण शान्ति समावृत हास्यमुखे नवनिधिदायिनि कलिमलहारिणि कामितफलप्रद हस्तयुते जय जय हे मधुसूदन कामिनि विद्यालक्ष्मि सदा पालय माम् विद्यालक्ष्मि सदा पालय माम्।
धिमि धिमि धिन् धिमि धिन् धिमि धिन् धिमि दुन्दुभिनादसुपूर्णमये घुम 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 शङ्खनिनादसुवाद्यनुते वेदपुराणेतिहाससुपूजित वैदिकमार्गप्रदर्शयुते जय जय हे मधुसूदन कामिनि धनलक्ष्मी परिपालय मां धनलक्ष्मी परिपालय माम्। अथ श्री धनलक्ष्मी स्तोत्रम्। धनदा उवाच देवी देवमुपागम्य नीलकण्ठ मम प्रियं कृपया पार्वती प्राह शङ्करं करुणाकरं। देव्युवाच ब्रूहि वल्लभसाधूनां दरिद्राणां कुटुम्बिनां दरिद्रदलनोपाय मञ्जसैव धनप्रदम्। शिव उवाच पूजयन् पार्वती वाक्यमिदमाह महेश्वरः उचितं जगदम्बासि तव भूतानुकम्पया ससीतं सानुजं रामं साञ्जनेयं सहानुगं प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमम्। धनदं श्रद्धानानां सद्यः सुलभकारकं योगक्षेमकरं सत्यं सत्यमेव वचो मम पठन्तः पाठयन्तोऽपि ब्रह्मणैरास्तिकोत्तमैः धनलाभो भवेदासु नाशमेति दरिद्रता सुभवान् स भवां भूत्यै भक्तिकल्पलतां शुभां प्रार्थयत्तां यथा कामं कामधेनुस्वरूपिणीं धन दे देवी दानशीले दयाकरे त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहं धरामरप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धर्मिके देहि यजमानाय सत्वरं रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखि सनमनोत्मूर्ते प्रसीद प्रणते मये आरक्तचरणाम्भोजे सिद्धि सर्वार्थदायिके दिव्याम्बरधरे दिव्ये दिव्यमाल्यानुशोभिते समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते शरच्चन्द्रमुखे नीले नीलनीरजलोचने चञ्चरीकचमुचारु श्रीहारकुटिलालके मत्ते भगवती मातः कलकण्ठरवामृते हासावलोकनैर्देव्ये भक्तचिन्तापहारिके रूपलावण्यतारुण्य कारुण्यगुणभाजने क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्बुजे रुद्रप्रकाशिते तत्त्वे धर्माधरे धरालये प्रयच्छ यजमानाय धनं धर्मेकसाधनं मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके कृपया करुरागारे पार्थितं कुरु मे शुभे वसुधे वसुधारूपे वसुवासववन्दिते धनदे यजमानाय वरदे वरदा भव ब्रह्मणे ब्राह्मणे पूज्ये पार्वती शिवशङ्करे स्तोत्रं दरिद्रताव्याधिं शमनं शोधनप्रदं श्रीकरे शङ्करे श्रीदे प्रसीद मयि किङ्करे पार्वतीश प्रसादेन सुरेश किङ्करेरितं श्रद्धया ये पठस्यन्ति पाठयिष्यन्ति भक्तितः सहस्रमयुतं लक्षं धनलाभो भवेद्ध्रुवं धनदाय नमस्तुभ्यं निधिपद्माधिपाय च भवन्तु त्वत्प्रसादान्मे धनधान्यादिसम्पदः। अङ्गं हरिः पुलकभूषणमाश्रयन्ति
भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपा प्रणहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायः विश्वामरेन्द्रपदविभ्रमदानदक्ष मानन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषेधतु मयि क्षणमीक्षणार्ध मिन्दीवरोदरसहोदरमिन्दिरायः आमीलिताक्षमधिगम्य मुदा मुकुन्द मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्षनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायः बाह्यन्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाया कालाम्बुदालिललितोरसिकैटभारेर्धाराधरे स्फुरत्या तडितङ्गनेव मातुः समस्तजगतां वहनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनायः प्राप्तं पदं प्रथमतः कलियत्प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्या पतेत्तदिहमन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकायाः दद्यादयानुपवनो द्रविडाम्बुधारा मस्मिन्न किञ्चन विहङ्गशिशो विषण्ये दुष्कर्मधर्ममपनीय चिराय दूरम् नारायणप्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते सृष्टिः प्रहिष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टिराया गिरिदेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिसुसंस्थितायै तस्मै नमस्तु भुवनैकगुरोत्तरुण्यै श्रुत्यै नमस्तु शुभकर्मफलप्रसूत्यै रत्यै नमस्तु रमणीयगुणार्णवायै शक्त्यै नमस्तु शतपत्रनिकेतनायै पुष्ट्यै नमस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालिकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभृत्ते नमस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि त्वं द्वन्द्वनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसै स्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांसुकगन्धमाल्यशोभे भगवते हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यं दिग्धस्थिभिः कनककुम्भमुखावसृष्ट सर्वाहिनी
लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिरमुभिरह्वं त्रये मयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः। अथ श्री अष्टलक्ष्मीस्तोत्रम्। सुमनसवन्दित सुन्दरि माधवी चन्द्र सहोदरि हेममये मुनिगणवन्दित मोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते पंकजवासिनि देवसुपूजित सद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदन कामिनि आदिलक्ष्मि सदा पालय माम् आदिलक्ष्मि सदा पालय माम्। अयि कलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदन कामिनि धान्यलक्ष्मि सदा पालय माम् धान्यलक्ष्मि सदा पालय माम्। जय जय वर्षिणि वैष्णव भार्गव मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजित शीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मि सदा पालय माम् धैर्यलक्ष्मि सदा पालय माम्। जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रद शास्त्रमये रथगजतुरगपदादि समावृत परिजनमण्डित लोकनुते हरिहर ब्रह्म सुपूजित सेवित ताप निवारण पादयुते जय जय हे मधुसूदन कामिनि गजलक्ष्मी परिपालय माम् गजलक्ष्मी परिपालय माम्। अयि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधि लोकहितैषिणि स्वरसप्तभूषित ज्ञानमये सकलसुरासुर देव मुनीश्वर मानव वन्दित पादयुते जय जय हे मधुसूदन कामिनि संतान लक्ष्मि सदा पालय माम् संतान लक्ष्मि सदा पालय माम्। जय कमलासनि सद्गतिदायिनि ज्ञान विकासिनि गानमये अनुदिनमर्चित कुङ्कुम धूसर भूषित वासित वाद्यनुते कनकधरा स्तुति वैभव वन्दित शङ्कर देशिक मान्यपदे जय जय हे मधुसूदन कामिनि विजयलक्ष्मि सदा पालय माम् विजयलक्ष्मि सदा पालय माम्। प्रणत सुरेश्वरि भारति भार्गवि लोक विनाशिनि रत्नमये मणिमय भूषित कर्ण विभूषण शान्ति समावृत हास्य मुखे नवनिधिदायिनि कलिमल हारिणि कामित फलप्रद हस्तयुते जय जय हे मधुसूदन कामिनि विद्यालक्ष्मि सदा पालय माम् विद्यालक्ष्मि सदा पालय माम्।
धिमि धिमि धिन् धिमि धिन् धिमि धिन् धिमि दुन्दुभिनादसुपूर्णमये घुम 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 शङ्खनिनादसुवाद्यनुते वेदपुराणेतिहास सुपूजित वैदिकमार्ग प्रदर्शयुते जय जय हे मधुसूदन कामिनि धनलक्ष्मी परिपालय माम् धनलक्ष्मी परिपालय माम्। अथ श्री धनलक्ष्मी स्तोत्रम्। धनदा उवाच देवी देवमुपागम्य नीलकण्ठ मम प्रियं कृपया पार्वती प्राह शङ्करं करुणाकरं। देव्युवाच ब्रूहि वल्लभसाधूनां दरिद्राणां कुटुम्बिनां दरिद्रदलनोपाय मञ्जसैव धनप्रदम्। शिव उवाच पूजयन् पार्वती वाक्यमिदमाह महेश्वरः उचितं जगदम्बासि तव भूतानुकम्पया ससीतं सानुजं रामं साञ्जनेयं सहानुगं प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमम्। धनदं श्रद्धानानां सद्यः सुलभकारकं योगक्षेमकरं सत्यं सत्यमेव वचो मम। पठन्तः पाठयन्तोऽपि ब्रह्मणैरास्तिकोत्तमैः धनलाभो भवेदासु नाशमेति दरिद्रता। सुभवान् स भवां भूत्यै भक्तिकल्पलतां शुभां प्रार्थयत्तां यथा कामं कामधेनुस्वरूपिणीं। धन दे देवी दानशीले दयाकरे त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहम्। धरामरप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धर्मिके देहि यजमानाय सत्वरं। रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखि सनमनोत्मूर्ते प्रसीद प्रणते मये। आरक्तचरणाम्भोजे सिद्धि सर्वार्थदायिके दिव्याम्बरधरे दिव्ये दिव्यमाल्यानुशोभिते समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते शरच्चन्द्रमुखे नीले नीलनीरजलोचने चञ्चरीकचमुचारु श्रीहारकुटिलालके मत्ते भगवती मातः कलकण्ठरवामृते हासावलोकनैर्देव्ये भक्तचिन्तापहारिके रूपलावण्यतारुण्य कारुण्यगुणभाजने क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्बुजे रुद्रप्रकाशिते तत्त्वे धर्माधरे धरालये प्रयच्छ यजमानाय धनं धर्मेकसाधनं मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके कृपया करुरागारे पार्थितं कुरु मे शुभे वसुधे वसुधारूपे वसुवासववन्दिते धनदे यजमानाय वरदे वरदा भव ब्रह्मणे ब्राह्मणे पूज्ये पार्वती शिवशङ्करे स्तोत्रं दरिद्रताव्याधिं शमनं शोधनप्रदं श्रीकरे शङ्करे श्रीदे प्रसीद मयि किङ्करे पार्वतीश प्रसादेन सुरेश किङ्करेरितं श्रद्धया ये पठस्यन्ति पाठयिष्यन्ति भक्तितः सहस्रमयुतं लक्षं धनलाभो भवेद्ध्रुवं धनदाय नमस्तुभ्यं निधिपद्माधिपाय च भवन्तु त्वत्प्रसादान्मे धनधान्यादिसम्पदः। अङ्गं हरिः पुलकभूषणमाश्रयन्ति
भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपा प्रणहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायः विश्वामरेन्द्रपदविभ्रमदानदक्ष मानन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषेदतु मयि क्षणमीक्षणार्ध मिन्दीवरोदरसहोदरमिन्दिरायः आमीलिताक्षमधिगम्य मुदा मुकुन्द आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्षनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायः बाह्यन्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाया कालाम्बुदालिललितोरसिकैटभारेर्धाराधरे स्फुरति या तडितङ्गनेव मातुः समस्तजगतां वहनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनायः प्राप्तं पदं प्रथमतः कलियत्प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्या पतेत्तदिहमन्थरमीक्षणार्धं मन्दालसं चमकरालयकन्यकायाः दद्यादयानुपवनो द्रविडाम्बुधारा मस्मिन्न किञ्चन विहङ्गशिशो विषण्ये दुष्कर्मधर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाः इष्टाविशिष्टमतयोऽपि यया दयार्द द्रष्ट्या त्रिविष्टपपदं सुलभं लभन्ते सृष्टिः प्रहिष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टिराया गिरिदेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिसुसंस्थितायै तस्मै नमस्तु भुवनैकगुरोत्तरुण्यै श्रुत्यै नमस्तु शुभकर्मफलप्रसूत्यै रत्यै नमस्तु रमणीयगुणार्णवायै शक्त्यै नमस्तु शतपत्रनिकेतनायै पुष्ट्यै नमस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालिकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभृत्ते नमस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि त्वं द्वन्द्वनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसे स्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवते हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम् दिग्धस्थिभिः कनककुम्भमुखावसृष्ट सर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष
लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिरमुभिरन्वं त्रये मयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः। अथ श्री अष्टलक्ष्मीस्तोत्रम्। सुमनसवन्दित सुन्दरि माधवी चन्द्र सहोदरि हेममये मुनिगणवन्दित मोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते पंकजवासिनि देवसुपूजित सद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदन कामिनि आदिलक्ष्मि सदा पालय माम् आदिलक्ष्मि सदा पालय माम्। अयि कलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदन कामिनि धान्यलक्ष्मि सदा पालय माम् धान्यलक्ष्मि सदा पालय माम्। जय जय वर्षिणि वैष्णव भार्गव मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजित शीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मि सदा पालय माम् धैर्यलक्ष्मि सदा पालय माम्। जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रद शास्त्रमये रथगजतुरगपदादि समावृत परिजनमण्डित लोकनुते हरिहर ब्रह्म सुपूजित सेवित ताप निवारण पादयुते जय जय हे मधुसूदन कामिनि गजलक्ष्मी परिपालय माम् गजलक्ष्मी परिपालय माम्। अयि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधि लोकहितैषिणि स्वरसप्तभूषित ज्ञानमये सकलसुरासुर देव मुनीश्वर मानव वन्दित पादयुते जय जय हे मधुसूदन कामिनि सन्तानलक्ष्मि सदा पालय माम् सन्तानलक्ष्मि सदा पालय माम्। जय कमलासनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदिनमर्चित कुङ्कुमधूसरभूषित वासित वाद्यनुते कनकधरास्तुति वैभववन्दित शङ्कर देशिक मान्यपदे जय जय हे मधुसूदन कामिनि विजयलक्ष्मि सदा पालय माम् विजयलक्ष्मि सदा पालय माम्। प्रणतसुरेश्वरि भारति भार्गवि लोकविनाशिनि रत्नमये मणिमय भूषित कर्ण विभूषण शांति समावृत हास्य मुखे नवनिधिदायिनि कलिमल हारिणि कामित फलप्रद हस्तयुते जय जय हे मधुसूदन कामिनि विद्यालक्ष्मि सदा पालय माम् विद्यालक्ष्मि सदा पालय माम्।
धिमि धिमि धिन् धिमि धिन् धिमि धिन् धिमि दुन्दुभिनादसुपूर्णमये घुम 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 शङ्खनिनादसुवाद्यनुते वेदपुराणेतिहाससुपूजित वैदिकमार्गप्रदर्शयुते जय जय हे मधुसूदन कामिनि धनलक्ष्मी परिपालय मां धनलक्ष्मी परिपालय माम्। अथ श्री धनलक्ष्मी स्तोत्रम्। धनदा उवाच देवी देवमुपागम्य नीलकण्ठ मम प्रियं कृपया पार्वती प्राह शङ्करं करुणाकरं। देव्युवाच ब्रूहि वल्लभसाधूनां दरिद्राणां कुटुम्बिनां दरिद्रदलनोपाय मञ्जसैव धनप्रदम्। शिव उवाच पूजयन् पार्वती वाक्यमिदमाह महेश्वरः उचितं जगदम्बासि तव भूतानुकम्पया ससीतं सानुजं रामं साञ्जनेयं सहानुगं प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमम्। धनदं श्रद्धानानां सद्यः सुलभकारकं योगक्षेमकरं सत्यं सत्यमेव वचो मम पठन्तः पाठयन्तोऽपि ब्रह्मणैरास्तिकोत्तमैः धनलाभो भवेदासु नाशमेति दरिद्रता सुभवान् स भवां भूत्यै भक्तिकल्पलतां शुभां प्रार्थयत्तां यथा कामं कामधेनुस्वरूपिणीं धन दे देवी दानशीले दयाकरे त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहं धरामरप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धर्मिके देहि यजमानाय सत्वरं रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखि सनमनोत्मूर्ते प्रसीद प्रणते मये आरक्तचरणाम्भोजे सिद्धि सर्वार्थदायिके दिव्याम्बरधरे दिव्ये दिव्यमाल्यानुशोभिते समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते शरच्चन्द्रमुखे नीले नीलनीरजलोचने चञ्चरीकचमुचारु श्रीहारकुटिलालके मत्ते भगवती मातः कलकण्ठरवामृते हासावलोकनैर्देव्यै भक्तचिन्तापहारिके रूपलावण्यतारुण्य कारुण्यगुणभाजने क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्बुजे रुद्रप्रकाशिते तत्त्वे धर्माधरे धरालये प्रयच्छ यजमानाय धनं धर्मेकसाधनं मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके कृपया करुरागारे पार्थितं कुरु मे शुभे वसुधे वसुधारूपे वसुवासववन्दिते धनदे यजमानाय वरदे वरदा भव ब्रह्मणे ब्राह्मणे पूज्ये पार्वती शिवशङ्करे स्तोत्रं दरिद्रताव्याधिं शमनं शोधनप्रदं श्रीकरे शङ्करे श्रीदे प्रसीद मयि किङ्करे पार्वतीश प्रसादेन सुरेश किङ्करेरितं श्रद्धया ये पठस्यन्ति पाठयिष्यन्ति भक्तितः सहस्रमयुतं लक्षं धनलाभो भवेद्ध्रुवं धनदाय नमस्तुभ्यं निधिपद्माधिपाय च भवन्तु त्वत्प्रसादान्मे धनधान्यादिसम्पदः। अङ्गं हरिः पुलकभूषणमाश्रयन्ति
भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपा प्रणहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्ष मानन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्ध मिन्दीवरोदरसहोदरमिन्दिरायः आमीलिताक्षमधिगम्य मुदा मुकुन्द मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्षनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायः बाह्यन्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाया कालाम्बुदालिललितोरसिकैटभारेर्धाराधरे स्फुरत्या तडितङ्गनेव मातुः समस्तजगतां वहनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनायः प्राप्तं पदं प्रथमतः कलियत्प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्या पतेत्तदिहमन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकायाः दद्यादयानुपवनो द्रविडाम्बुधारा मस्मिन्न किञ्चन विहङ्गशिशो विषण्ये दुष्कर्मधर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द द्रष्ट्या त्रिविष्टपपदं सुलभं लभन्ते सृष्टिः प्रहिष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टिराया गिरिदेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिसुसंस्थितायै तस्मै नमस्तु भुवनैकगुरोत्तरुण्यै श्रुत्यै नमस्तु शुभकर्मफलप्रसूत्यै रत्यै नमस्तु रमणीयगुणार्णवायै शक्त्यै नमस्तु शतपत्रनिकेतनायै पुष्ट्यै नमस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालिकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभृत्ते नमस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि त्वं द्वन्द्वनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसै स्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांसुकगन्धमाल्यशोभे भगवते हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम् दिग्धस्थिभिः कनककुम्भमुखावसृष्ट सर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष
लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिरमुभिरन्ध्वं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः। अथ श्री अष्टलक्ष्मीस्तोत्रम्। सुमनसवन्दित सुन्दरि माधवी चन्द्र सहोदरि हेममये मुनिगणवन्दित मोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते पंकजवासिनि देवसुपूजित सद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदन कामिनि आदिलक्ष्मि सदा पालय माम् आदिलक्ष्मि सदा पालय माम्। अयि कलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदन कामिनि धान्यलक्ष्मि सदा पालय माम् धान्यलक्ष्मि सदा पालय माम्। जय जय वर्षिणि वैष्णव भार्गव मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजित शीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मि सदा पालय माम् धैर्यलक्ष्मि सदा पालय माम्। जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रद शास्त्रमये रथगजतुरगपदादि समावृत परिजनमण्डित लोकनुते हरिहर ब्रह्म सुपूजित सेवित ताप निवारण पादयुते जय जय हे मधुसूदन कामिनि गजलक्ष्मी परिपालय माम् गजलक्ष्मी परिपालय माम्। अयि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधि लोकहितैषिणि स्वरसप्तभूषित ज्ञानमये सकलसुरासुरदेव मुनीश्वर मानववन्दित पादयुते जय जय हे मधुसूदन कामिनि सन्तानलक्ष्मि सदा पालय माम् सन्तानलक्ष्मि सदा पालय माम्। जय कमलासनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदिनमर्चित कुङ्कुमधूसरभूषित वासित वाद्यनुते कनकधरास्तुति वैभववन्दित शङ्कर देशिक मान्यपदे जय जय हे मधुसूदन कामिनि विजयलक्ष्मि सदा पालय माम् विजयलक्ष्मि सदा पालय माम्। प्रणतसुरेश्वरि भारति भार्गवि लोकविनाशिनि रत्नमये मणिमयभूषित कर्णविभूषण शान्ति समावृत हास्यमुखे नवनिधिदायिनि कलिमलहारिणि कामितफलप्रद हस्तयुते जय जय हे मधुसूदन कामिनि विद्यालक्ष्मि सदा पालय माम् विद्यालक्ष्मि सदा पालय माम्।
धिमि धिमि धिन् धिमि धिन् धिमि धिन् धिमि दुन्दुभिनादसुपूर्णमये घुम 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 शङ्खनिनादसुवाद्यनुते वेदपुराणेतिहाससुपूजित वैदिकमार्गप्रदर्शयुते जय जय हे मधुसूदन कामिनि धनलक्ष्मी परिपालय मां धनलक्ष्मी परिपालय माम्। अथ श्री धनलक्ष्मी स्तोत्रम्। धनदा उवाच देवी देवमुपागम्य नीलकण्ठ मम प्रियं कृपया पार्वती प्राह शङ्करं करुणाकरं। देव्युवाच ब्रूहि वल्लभसाधूनां दरिद्राणां कुटुम्बिनां दरिद्रदलनोपाय मञ्जसैव धनप्रदम्। शिव उवाच पूजयन् पार्वती वाक्यमिदमाह महेश्वरः उचितं जगदम्बासि तव भूतानुकम्पया ससीतं सानुजं रामं साञ्जनेयं सहानुगं प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमम्। धनदं श्रद्धानानां सद्यः सुलभकारकं योगक्षेमकरं सत्यं सत्यमेव वचो मम पठन्तः पाठयन्तोऽपि ब्रह्मणैरास्तिकोत्तमैः धनलाभो भवेदासु नाशमेति दरिद्रता सुभवान् स भवां भूत्यै भक्तिकल्पलतां शुभां प्रार्थयत्तां यथा कामं कामधेनुस्वरूपिणीं धन दे देवी दानशीले दयाकरे त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहं धरामरप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धर्मिके देहि यजमानाय सत्वरं रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखि सनमनोत्मूर्ते प्रसीद प्रणते मये आरक्तचरणाम्भोजे सिद्धि सर्वार्थदायिके दिव्याम्बरधरे दिव्ये दिव्यमाल्यानुशोभिते समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते शरच्चन्द्रमुखे नीले नीलनीरजलोचने चञ्चरीकचमुचारु श्रीहारकुटिलालके मत्ते भगवती मातः कलकण्ठरवामृते हासावलोकनैर्देव्ये भक्तचिन्तापहारिके रूपलावण्यतारुण्य कारुण्यगुणभाजने क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्बुजे रुद्रप्रकाशिते तत्त्वे धर्माधरे धरालये प्रयच्छ यजमानाय धनं धर्मेकसाधनं मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके कृपया करुरागारे पार्थितं कुरु मे शुभे वसुधे वसुधारूपे वसुवासववन्दिते धनदे यजमानाय वरदे वरदा भव ब्रह्मणे ब्राह्मणे पूज्ये पार्वती शिवशङ्करे स्तोत्रं दरिद्रताव्याधिं शमनं शोधनप्रदं श्रीकरे शङ्करे श्रीदे प्रसीद मयि किङ्करे पार्वतीश प्रसादेन सुरेश किङ्करेरितं श्रद्धया ये पठस्यन्ति पाठयिष्यन्ति भक्तितः सहस्रमयुतं लक्षं धनलाभो भवेद्ध्रुवं धनदाय नमस्तुभ्यं निधिपद्माधिपाय च भवन्तु त्वत्प्रसादान्मे धनधान्यादिसम्पदः। इति श्री धनलक्ष्मी स्तोत्रं सम्पूर्णम्।